हरिः ओम्। भद्रं कर्णेभिः नाम पुतरासो यतरा पितारो भवन्ति मानो मध्या देवी खटरजुगन्तोः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः साम शान्तिरेधि। हरिः ओम्। ॐ अङ्गहरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालं अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। ॐ हिरण्यवर्णां हरिणी सुवर्णरजतस्रजां चन्द्रां हिरण्मयी लक्ष्मी जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यविन्देयं रामस्तं पुरुषानहम् अश्वपूर्वारथमध्या अस्तिनादप्रमोदिनी श्रियं देवीमुपन्वये श्रीमां देवी जुषतां गृहा गन्धद्वारान्दुराधस्थ नित्यपुष्टां करीषिणी ईश्वरी सर्वभूतानं त्वामिहोपहूय श्रियं मनसा काममाकूतिं गातुं सत्यमसीमहि वसुनारूपमन्त्रस्य महिश्रीशयताय स कर्दमेन प्रजा भूत्वा मयि सम्भव कर्दमं श्रियं वासय मे कुले मातरं पद्ममालिनी आपं सर्जन्त सिद्धानि विक्लितं वसमे गृहे नीतदेवी मातरं त्वं वासय मे कुले आग्रं पुष्करिणी।